शेषाचल गरुडाचल वृषभाचल नारायणाचलाञ्जनाचलादिशिखरिमालाकुलस्य नाथमुखबोधनिधि वीथिगुणसाभरण सत्त्वनिधि तत्त्वनिधि भक्तिगुणपूर्ण श्रीशैलपूर्ण गुणवशं वद परमपुरुष कृपापूर विभ्रमदतुङ्गशृङ्ग गलद्गगन गङ्गा समालिङ्गितस्य सीमातिकगुण रामानुजमुनि नामाङ्कित बहुभूमाश्रय सुरधामालय वनरामायत वनसीमा परिवृत विशङ्कटतट निरन्तर विजृम्भित भक्तिरस निर्झरानन्तार्याहार्य प्रस्रवण धारापूर विभ्रमद सलिल भरभरित महातटाकमण्डितस्य कलिकर्दम मलमर्दन कलितोद्यम विलसद्यम नियमादिम मुनिगण निषेव्यमाण प्रत्यक्षी भवन्निज सलिल समज्जन नमज्जन निखिल पापनाशन पापनाशन तीर्थाध्यासितस्य मुरारिसेवक जराधिपीडित निरार्ति जीवन निराशभूसुर वराति सुन्दर सुराङ्गनारति कराङ्ग सौष्ठव कुमारताकृति कुमारतारक समापनो।